श्रीदेव्या अथर्वशीर्षम्। ॐ सर्वे वै देवा देवीमुपतस्थुः कासि त्वं महादेवीति साब्रवीत्। अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं चाशून्यं च। अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये। अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत्। वेदोऽहं वेदोऽहं विद्याहं विद्याहं अजाहं मनजाहं अधश्चोर्ध्वं च तीर्कचाहम्। अहं रुद्रे भिर्वसुभिश्चरामि। अहमादित्यै ऋत्विश्वदेवैः अहमित्रावरुणो उभौ बिभर्मि। अहमिन्द्राग्नि अहमसिनो उभौ। अहं सोमं त्वष्टारं पूषणं भगं दधामि। अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि। अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्वते। अहं राष्ट्रे सङ्गमने वसूनां चिकितुषि प्रथिमा यज्ञानाम्। अहं श्रुवे पितरमस्य मूर्धन मम योनिरसवन्तः समुद्रे यैवं वेद स देवीं सम्पदमाप्नोति। ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम्। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणं प्रपद्यामहे। सुरान्नासित्रे ते नमः। देवीं वाजमजयन्त देवास्तां विश्वरूपाः वसवो वदन्ति। सा नो मरेन्द्रमूर्जं दुहुना धेनुर्वागस्मानुपसुष्टदयतु। कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवां। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। आदितिर्याजादिष्टदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः कमला भद्रपाणिर्गुहा हसा मातरस्वाभमिन्द्रः। पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्योम्। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या। एवं वेद सशोकं तरति। नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः। शैषाष्टौ वसवः शैषैकादश रुद्राः शैषा द्वादशादित्याः शैषा विश्वदेवाः सोमपा असोमपाश्च शैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शैषा सत्त्वरजस्तमांसि शैषा ब्रह्मविष्णुरुद्ररूपिणी शैषा प्रजापतीन्द्रमनवः शैषा ग्रहनक्षत्रज्योतिषी कलाकाष्ठादिकालरूपिणी। तामहं प्रणमोमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां। वेदिकारसंयुक्तं द्वित्रिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम्। एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानम्बुराशयः। वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्तसमन्वितम्। सूर्यो वामस्रोतबिन्दु संयुक्तस्तातृतीयकः नारायणेन समश्रु वायुश्चाधर्युक्ततः। विच्चे नवारणपूर्णः शान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्तां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवससां भक्तकां दुधां भजे। नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते यज्ञेया। यस्यानन्तो न लभ्यते तस्मादुच्यते अनन्ता। यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या। यस्या जननं नो लभ्यते तस्मादुच्यते अजा। एकैव सर्वत्र वर्तते तस्मादुच्यते एका। एकैव विश्वरूपिणी तस्मादुच्यते नैका। अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति। मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्तमयातीता शून्यानां शून्यसाक्षिणी। यस्याः परतरं नास्ति सहसा दुर्गा प्रकीर्तिता। तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम्। इदम् अथर्वशीर्षं योधीते स चाथर्वशीर्ष जपफलमाप्नोति। इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति। शतलक्षं प्रजप्त्वापि षोडशा सिद्धिं च विन्दति। शताष्टोत्तरं चास्य पुरश्चर्यार्विधिः स्मृतः। दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते। महादुर्गाणि तरति महादेव्या प्रसादतः। सायमधीयानो दिवसकृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति। निशीते तुरीयसन्ध्यायां जपत्वा वागसिद्धिर्भवति। नूतनायां प्रतिमायां जपत्वा देवतासान्निध्यं भवति। प्राणप्रतिष्ठायां जपत्वा प्राणानां प्रतिष्ठा भवति। भौमाश्विनां महादेवी सन्निधौ जपत्वा महामृत्युं तरति। सा महामृत्युं तरति। एवं वेद। ॐ सर्वे वै देवा देवीमुपतस्थुः कासि त्वं महादेवीति साब्रवीत्। अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं चाशून्यं च। अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये। अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत्। वेदोऽहं वेदोऽहं विद्याहं विद्याहम् अजाहं मनजाहम्। अधश्चोर्ध्वं च तीर्कच्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यै ऋत्विश्वदेवैः अहमित्रावरुणो उभौ बिभर्मि अहमिन्द्राग्नि अहमसिनो उभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मति सुप्राप्ये यजमानाय सुन्वते अहं राष्ट्रे संगमने वसूनां चिकितुषी प्रथिमा यज्ञानाम् अहं श्रुवे पितरमस्य मूर्धन मम योनिरसवन्तः समुद्रे यैवं वेद स देवीं सम्पदमाप्नोति। ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणं प्रपद्यामहे। सुरान्नासित्रेते नमः। देवीं वाजमजयन्त देवास्तां विश्वरूपाः वसवो वदन्ति। सा नो मरेन्द्रमूर्जं दुहुना धेनुर्वागस्मानुपसुष्टदयतु। कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवां। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। आदितिर्याजादिष्टदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः कमला वज्रपाणिर्गुहा हसा मातरस्वाभमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्योम्। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या एवं वेद सशोकं तरति। नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः। शैषाष्टौ वसवः शैषैकादश रुद्राः शैषा द्वादशादित्याः शैषा विश्वदेवाः सोमपा असोमपाश्च शैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शैषा सत्त्वरजस्तमांसि शैषा ब्रह्मविष्णुरुद्ररूपिणी शैषा प्रजापतीन्द्रमनवः शैषा ग्रहनक्षत्रज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणमोमि नित्यं। पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां। वेदिकारसंयुक्तं द्वित्रिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम्। एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानम्बुराशयः। वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्तसमन्वितम्। सूर्यो वामस्रोतबिन्दु संयुक्तस्तातृतीयकः नारायणेन समस्रो वायुश्चाधर्युक्ततः। विच्चे नवार्णपूर्णः शान्महदानन्ददायकः। हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवससां भक्तकामदुधां भजे। नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं। यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते यज्ञेया। यस्यानन्तो न लभ्यते तस्मादुच्यते अनन्ता। यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या। यस्या जननं नो लभ्यते तस्मादुच्यते यजा। एकैव सर्वत्र वर्तते तस्मादुच्यते एका। एकैव विश्वरूपिणी तस्मादुच्यते नैका। अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति। मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्तमयातीता शून्यानां शून्यसाक्षिणी। यस्याः परतरं नास्ति सहसा दुर्गा प्रकीर्तिता। तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम्। इदम् अथर्वशीर्षं योधीते स चाथर्वशीर्ष जपफलमाप्नोति। इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति। शतलक्षं प्रजप्त्वापि षोडशा सिद्धिं च विन्दति। शताष्टोत्तरं चास्य पुरश्चर्यार्विधिः स्मृतः। 10 वारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते। महादुर्गाणि तरति महादेव्या प्रसादतः। सायमधीयानो दिवसकृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति। निशीते तुरीयसन्ध्यायां जपत्वा वागसिद्धिर्भवति। नूतनायां प्रतिमायां जपत्वा देवतासान्निध्यं भवति। प्राणप्रतिष्ठायां जपत्वा प्राणानां प्रतिष्ठा भवति। भौमाश्विनां महादेवी सन्निधौ जपत्वा महामृत्युं तरति। सा महामृत्युं तरति। एवं वेद। ॐ सर्वे वै देवा देवीमुपतस्थुः कासि त्वं महादेवीति साब्रवीत्। अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं चाशून्यं च। अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये। अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत्। वेदोऽहं वेदोऽहं विद्याहं विद्याहम् अजाहं मनजाहम् अधश्चोर्ध्वं च तीर्कच्चाहम्। अहं रुद्रे भिर्वसुभिश्चरामि। अहमादित्ये ऋत्विश्वदेवैः अहमित्रावरुणो उभौ बिभर्मि। अहमिन्द्राग्नि अहमसिनो उभौ। अहं सोमं त्वष्टारं पूषणं भगं दधामि। अहं विष्णुमुरुक्रमं ब्रह्माणमत प्रजापतिं दधामि। अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्वते। अहं राष्ट्रे सङ्गमने वसूनां चिकितुषि प्रथिमा यज्ञानाम् अहं श्रुवे पितरमस्य मूर्धन मम योनिरसवन्तः समुद्रे एवं वेद स देवीं सम्पदमाप्नोति। ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम्। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणं प्रपद्यामहे। सुरान्नासित्रे ते नमः। देवीं वाजमजयन्त देवास्तां विश्वरूपाः वसवो वदन्ति। सा नो मरेन्द्रमूर्जं दुहुना धेनुर्वागस्मानुपसुष्टदयतु। कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवां। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। आदितिर्याजादिष्टदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः कमला वज्रपाणिर्गुहा हसा मातरस्वाभमिन्द्रः। पुनर्गुहा सकला मायया च पुरुच्चैषा विश्वमातादिविद्योम्। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या एवं वेद सशोकं तरति। नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः। शैषाष्टौ वसवः शैषैकादश रुद्राः शैषा द्वादशादित्याः शैषा विश्वदेवाः सोमपा असोमपाश्च शैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शैषा सत्त्वरजस्तमांसि शैषा ब्रह्मविष्णुरुद्ररूपिणी शैषा प्रजापतीन्द्रमनवः शैषा ग्रहनक्षत्रज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणमोमि नित्यं। पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां। वेदिकारसंयुक्तं द्वित्रिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम्। एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानम्बुराशयः। वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्तसमन्वितम्। सूर्यो वामस्रोतबिन्दु संयुक्तस्ता तृतीयकः नारायणेन समस्रो वायुश्चाधर्युक्ततः। विच्चे नवारणपूर्णः शान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यं वरदाभयहस्तकां त्रिनेत्रां रक्तवससां भक्तकां दुधां भजे। नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते यज्ञेया। यस्यानन्तो न लभ्यते तस्मादुच्यते अनन्ता। यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या। यस्या जननं नो लभ्यते तस्मादुच्यते अजा। एकैव सर्वत्र वर्तते तस्मादुच्यते एका। एकैव विश्वरूपिणी तस्मादुच्यते नैका। अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति। मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्तमयातीता शून्यानां शून्यसाक्षिणी। यस्याः परतरं नास्ति सहसा दुर्गा प्रकीर्तिता। तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतुहं संसारार्णवतारिणीम्। इदम् अथर्वशीर्षं योधीते स चाथर्वशीर्ष जपफलमाप्नोति। इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति। शतलक्षं प्रजप्त्वापि षोडशा सिद्धिं च विन्दति। शताष्टोत्तरं चास्य पुरश्चर्यार्विधिः स्मृतः। दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते। महादुर्गाणि तरति महादेव्या प्रसादतः। सायमधीयानो दिवसकृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति। निशीते तुरीयसन्ध्यायां जपत्वा वागसिद्धिर्भवति। नूतनायां प्रतिमायां जपत्वा देवता सान्निध्यं भवति। प्राणप्रतिष्ठायां जपत्वा प्राणानां प्रतिष्ठा भवति। भौमाश्विनां महादेवी सन्निधौ जपत्वा महामृत्युं तरति। सा महामृत्युं तरति। एवं वेद।